ॐ देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरूधरां महागौरी भजें। पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरूवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। सर्वसिद्धिप्रद महागौरी कवचम्। सदाशिवर्षिर्देवी उष्णिच्छन्दः उदीरितं विनियोगश्च देवेशी सततं मन्त्रसिद्धये। मस्तकं पार्वती पातु पातु पञ्चाननप्रिया केशं पातु मुखं चण्डी भारती रुधिरप्रिया। कण्ठं पातु स्तनं पातु कपालं पातु चैव हि काली करालवदना विचित्रा चित्रघण्टिनी। वक्षस्थलं नाभिमूलं दुर्गा त्रिपुरसुन्दरी दक्षहस्तं पातु तारा सर्वाङ्गी शव्यमेव च। विश्वेश्वरी पृष्ठदेशं नेत्रं पातु महेश्वरी हृत्पद्मं कालिका पातु कण्ठं पातु नभोगतं। नारायणी गुह्यदेशं मेढ्रं मेढ्रेश्वरी तथा पादयुग्मं जया पातु सुन्दरी चाङ्गुलीषु च। षट्पद्मवासनी पातु सर्वपद्मं निरन्तरम् इडा च पिङ्गला पातु सुषुम्ना पातु सर्वदा। धनं धनेश्वरी पातु अन्नपूर्णा सदावतु राज्यं राज्येश्वरी पातु नित्यं मां चण्डिकावतु। जीवं मां पार्वती सम्पातु मातङ्गी पातु सर्वदा। छिन्ना धूमा च भीमा च भये पातु जले वने। कौमारी चैव वाराही नारसिंही यशो मम पातु नित्यं भद्रकाली श्मशानालयवासिनी। उदरे सर्वदा पातु सर्वाणि सर्वमङ्गला। जगन्माता जयं पातु नित्यं कैलासवासिनी। शिवप्रिया सुतं पातु सुतां पर्वतनन्दिनी। त्रैलोक्यं पातु बगला भुवनं भुवनेश्वरी। सर्वाङ्गं पातु विजया पातु नित्यं च पार्वती। चामुण्डा पातु मे रोमकूपं सर्वार्थसाधनी। ब्रह्माण्डं मे महाविद्या पातु नित्यं मनोहरा। लिङ्गं लिङ्गेश्वरी पातु महापीठे महेश्वरी। सदाशिवप्रिया पातु नित्यं पातु सुरेश्वरी। गौरी मे सन्धिदेशं च पातु वै त्रिपुरेश्वरी। सुरेश्वरी सदा पातु अश्मशाने च सवेवतु। कुम्भके रेचके चैव पूरके काममन्दिरे। कामाख्या कामनिलयं पातु दुर्गा महेश्वरी। डाकिनी काकिनी पातु नित्यं च शाकिनी तथा। हाकिनी लाकिनी पातु राकिनी पातु सर्वदा। ज्वालामुखी सदा पातु मुख्यमध्ये शिवावतु। तारिणी विभवे पातु भवानी च भवेवतु। त्रैलोक्यमोहनी पातु सर्वाङ्गं विजयावतु। राजकुले महाद्युते संग्रामे शत्रुसङ्कटे। प्रचण्डा साधकं मां च पातु भैरवमोहनी। श्रीराजमोहिनी पातु राजद्वारे विपत्तिषु। सम्प्रत्प्रदा भैरवी च पातु बालबलं मम। नित्यं मां शम्भुवनिता पातु मां त्रिपुरान्तका। इत्येवं कथितं रहस्यं सर्वकालिकं। भक्तिदं मुक्तिदं सौख्यं सर्वसम्पत्प्रदायकं। यः पठेत् प्रातरुत्थाय साधकेन्द्रो भवेद्भुवि। कुजवारे चतुर्दश्य ममायां मन्दवासरे। यः पठेत् मानवो भक्त्या स याति शिवमन्दिरं। गुरौ गुरुं समभ्यर्च्य यः पठेत् साधकोत्तमः। स याति भवनं देव्याः सत्यं सत्यं न संशयः। एवं यदि वरारोहे पठेद्भक्तिपरायणः। मन्त्रसिद्धिर्भवेत् तस्य चाचिरान्नात्र संशयः। सत्यं लक्ष्यपुरश्चर्यफलं प्राप्य शिवां यजेत्। राजमार्गं शिवमार्गं प्राप्य जीवः शिवो भवेत्। पठित्वा कवचं स्तोत्रं मुक्तिमाप्नोति निश्चितम्। पठित्वा कवचं स्तोत्रं दशविद्यां यजेद्यदि। विद्यासिद्धिर्मन्त्रसिद्धिर्भवत्येव न संशयः। तदैव ताम्बूलैः सिद्धिर्जायते नात्र संशयः। असवसिद्धिश्चिता सिद्धिर्दुर्लभा धरणीतले। अयत्नसुभगा सिद्धिस्ताम्बूलान्नात्र संशयः। निशामुखे निशायाञ्च महाकाले निशान्तके। पठेद्भक्त्या महेशानि गाणपत्यं लभेत् स यः। श्रीमुण्डमालातन्त्रान्तर्गत श्रीमहागौरी महादुर्गा महाविद्या कवचं सम्पूर्णं। जय जय श्री दुर्गार्पणमस्तु। ॐ देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः। महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम्। अष्टमं महागौरी त्रिनेत्रां। वराभीतिकरां त्रिशूल डमरूधरां महागौरी भजें। पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां। मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलमण्डितां। प्रफुल्लवन्दना पल्लवाधरां। कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। सर्वसिद्धिप्रद महागौरी कवचम्। सदाशिवर्षिर्देवी उष्णिच्छन्दः उदीरितं विनियोगश्च देवेशी सततं मन्त्रसिद्धये। मस्तकं पार्वती पातु पातु पञ्चाननप्रिया केशं पातु मुखं चण्डी भारती रुधिरप्रिया। कण्ठं पातु स्तनं पातु कपालं पातु चैव हि काली करालवदना विचित्रा चित्रघण्टिनी। वक्षस्थलं नाभिमूलं दुर्गा त्रिपुरसुन्दरी दक्षहस्तं पातु तारा सर्वाङ्गी शव्यमेव च। विश्वेश्वरी पृष्ठदेशं नेत्रं पातु महेश्वरी हृत्पद्मं कालिका पातु कण्ठं पातु नभोगतं। नारायणी गुह्यदेशं मेढ्रं मेढ्रेश्वरी तथा पादयुग्मं जया पातु सुन्दरी चाङ्गुलीषु च। षट्पद्मवासनी पातु सर्वपद्मं निरन्तरम् इडा च पिङ्गला पातु सुषुम्ना पातु सर्वदा। धनं धनेश्वरी पातु अन्नपूर्णा सदावतु राज्यं राज्येश्वरी पातु नित्यं मां चण्डिकावतु। जीवं मां पार्वती सम्पातु मातङ्गी पातु सर्वदा। छिन्ना धूमा च भीमा च भये पातु जले वने। कौमारी चैव वाराही नारसिंही यशो मम पातु नित्यं भद्रकाली श्मशानालयवासिनी। उदरे सर्वदा पातु सर्वाणि सर्वमङ्गला जगन्माता जयं पातु नित्यं कैलासवासिनी। शिवप्रिया सुतं पातु सुतां पर्वतनन्दिनी त्रैलोक्यं पातु बगला भुवनं भुवनेश्वरी। सर्वाङ्गं पातु विजया पातु नित्यं च पार्वती चामुण्डा पातु मे रोमकूपं सर्वार्थसाधनी। ब्रह्माण्डं मे महाविद्या पातु नित्यं मनोहरा लिङ्गं लिङ्गेश्वरी पातु महापीठे महेश्वरी। सदाशिवप्रिया पातु नित्यं पातु सुरेश्वरी गौरी मे सन्धिदेशं च पातु वै त्रिपुरेश्वरी। सुरेश्वरी सदा पातु श्मशाने च सवेवतु कुम्भके रेचके चैव पूरके काममन्दिरे। कामाख्या कामनिलयं पातु दुर्गा महेश्वरी डाकिनी काकिनी पातु नित्यं च शाकिनी तथा। हाकिनी लाकिनी पातु राकिनी पातु सर्वदा ज्वालामुखी सदा पातु मुख्यमध्ये शिवावतु। तारिणी विभवे पातु भवानी च भवेवतु त्रैलोक्यमोहनी पातु सर्वाङ्गं विजयावतु। राजकुले महाद्युते संग्रामे शत्रुसङ्कटे प्रचण्डा साधकं मां च पातु भैरवमोहनी। श्रीराजमोहिनी पातु राजद्वारे विपत्तिषु सम्प्रदा भैरवी च पातु बालबलं मम। नित्यं मां शम्भुवनिता पातु मां त्रिपुरान्तका। इत्येवं कथितं रहस्यं सर्वकालिकम्। भक्तिदं मुक्तिदं सौख्यं सर्वसम्पत्प्रदायकम्। यः पठेत् प्रातरुत्थाय साधकेन्द्रो भवेद्भुवि। कुजवारे चतुर्दश्या ममायां मन्दवासरे। यः पठेत् मानवो भक्त्या स याति शिवमन्दिरम्। गुरौ गुरुं समभ्यर्च्य यः पठेत् साधकोत्तमः स याति भवनं देव्याः सत्यं सत्यं न संशयः। एवं यदि वरारोहे पठेद्भक्तिपरायणः मन्त्रसिद्धिर्भवेत् तस्य चाचिरान्नात्र संशयः। सत्यं लक्ष्यपुरश्चर्या फलं प्राप्य शिवां यजेत्। राजमार्गं शिवमार्गं प्राप्य जीवः शिवो भवेत्। पठित्वा कवचं स्तोत्रं मुक्तिमाप्नोति निश्चितम्। पठित्वा कवचं स्तोत्रं दशविद्यां यजेद्यदि विद्यासिद्धिर्मन्त्रसिद्धिर्भवत्येव न संशयः। तदैव ताम्बूलैः सिद्धिर्जायते नात्र संशयः। असवसिद्धिश्चिता सिद्धिर्दुर्लभा धरणीतले। अयत्नसुभगा सिद्धिस्ताम्बूलान्नात्र संशयः। निशामुखे निशायाञ्च महाकाले निशान्तके पठेद्भक्त्या महेशानि गाणपत्यं लभेत् स यः। श्रीमुण्डमालातन्त्रान्तर्गत श्रीमहागौरी महादुर्गा महाविद्याकवचं सम्पूर्णं। जय जय श्री दुर्गार्पणमस्तु। ॐ देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरूधरां महागौरी भजें। पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरूवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। सर्वसिद्धिप्रद महागौरी कवचम्। सदाशिव ऋषिर्देवी उष्णिक् उदीरितं। विनियोगश्च देवेशी सततं मन्त्रसिद्धये। मस्तकं पार्वती पातु पातु पञ्चाननप्रिया। केशं पातु मुखं चण्डी भारती रुधिरप्रिया। कण्ठं पातु स्तनं पातु कपालं पातु चैव हि। काली करालवदना विचित्रा चित्रघण्टिनी। वक्षस्थलं नाभिमूलं दुर्गा त्रिपुरसुन्दरी। दक्षहस्तं पातु तारा सर्वाङ्गी सव्यमेव च। विश्वेश्वरी पृष्ठदेशं नेत्रं पातु महेश्वरी। हृत्पद्मं कालिका पातु कण्ठं पातु नभोगतं। नारायणी गुह्यदेशं मेढ्रं मेढ्रेश्वरी तथा। पादयुग्मं जया पातु सुन्दरी चाङ्गुलीषु च। षट्पद्मवासनी पातु सर्वपद्मं निरन्तरम्। इडा च पिङ्गला पातु सुषुम्ना पातु सर्वदा। धनं धनेश्वरी पातु अन्नपूर्णा सदावतु। राज्यं राज्येश्वरी पातु नित्यं मां चण्डिकावतु। जीवं मां पार्वती सम्पातु मातङ्गी पातु सर्वदा। छिन्ना धूमा च भीमा च भये पातु जले वने। कौमारी चैव वाराही नारसिंही यशो मम। पातु नित्यं भद्रकाली श्मशानालयवासिनी। उदरे सर्वदा पातु सर्वाणि सर्वमङ्गला। जगन्माता जयं पातु नित्यं कैलासवासिनी। शिवप्रिया सुतं पातु सुतां पर्वतनन्दिनी। त्रैलोक्यं पातु बगला भुवनं भुवनेश्वरी। सर्वाङ्गं पातु विजया पातु नित्यं च पार्वती। चामुण्डा पातु मे रोमकूपं सर्वार्थसाधनी। ब्रह्माण्डं मे महाविद्या पातु नित्यं मनोहरा। लिङ्गं लिङ्गेश्वरी पातु महापीठे महेश्वरी। सदाशिवप्रिया पातु नित्यं पातु सुरेश्वरी। गौरी मे सन्धिदेशं च पातु वै त्रिपुरेश्वरी। सुरेश्वरी सदा पातु श्मशाने च सवेवतु। कुम्भके रेचके चैव पूरके काममन्दिरे। कामाख्या कामनिलयं पातु दुर्गा महेश्वरी। डाकिनी काकिनी पातु नित्यं च शाकिनी तथा। हाकिनी लाकिनी पातु राकिनी पातु सर्वदा। ज्वालामुखी सदा पातु मुख्यमध्ये शिवावतु। तारिणी विभवे पातु भवानी च भवेवतु। त्रैलोक्यमोहनी पातु सर्वाङ्गं विजयावतु। राजकुले महाद्युते सङ्ग्रामे शत्रुसङ्कटे। प्रचण्डा साधकं मां च पातु भैरवमोहनी। श्रीराजमोहिनी पातु राजद्वारे विपत्तिषु। सम्प्रत्प्रदा भैरवी च पातु बालबलं मम। नित्यं मां शम्भुवनिता पातु मां त्रिपुरान्तका। इत्येवं कथितं रहस्यं सर्वकालिकं। भक्तिदं मुक्तिदं सौख्यं सर्वसम्पत्प्रदायकं। यः पठेत् प्रातरुत्थाय साधकेन्द्रो भवेद्भुवि। कुजवारे चतुर्दश्य ममायां मन्दवासरे। यः पठेत् मानवो भक्त्या स याति शिवमन्दिरं। गुरौ गुरुं समभ्यर्च्य यः पठेत् साधकोत्तमः। स याति भवनं देव्याः सत्यं सत्यं न संशयः। एवं यदि वरारोहे पठेद्भक्तिपरायणः। मन्त्रसिद्धिर्भवेत् तस्य चाचिरान्नात्र संशयः। सत्यं लक्ष्यपुरश्चर्यफलं प्राप्य शिवां यजेत्। राजमार्गं शिवमार्गं प्राप्य जीवः शिवो भवेत्। पठित्वा कवचं स्तोत्रं मुक्तिमाप्नोति निश्चितम्। पठित्वा कवचं स्तोत्रं दशविद्यां यजेद्यदि। विद्यासिद्धिर्मन्त्रसिद्धिर्भवत्येव न संशयः। तदैव ताम्बूलैः सिद्धिर्जायते नात्र संशयः। असवसिद्धिश्चिता सिद्धिर्दुर्लभा धरणीतले। अयत्नसुभगा सिद्धिस्ताम्बूलान्नात्र संशयः। निशामुखे निशायाञ्च महाकाले निशान्तके। पठेद्भक्त्या महेशानि गाणपत्यं लभेत् स यः। श्रीमुण्डमालातन्त्रान्तर्गत श्रीमहागौरी महादुर्गा महाविद्याकवचं सम्पूर्णं। जय जय श्री दुर्गार्पणमस्तु। ॐ देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरूधरां महागौरी भजें। पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। सर्वसिद्धिप्रद महागौरी कवचम्। सदाशिवर्षिर्देवी उष्णिच्छन्दः उदीरितं विनियोगश्च देवेशी सततं मन्त्रसिद्धये। मस्तकं पार्वती पातु पातु पञ्चाननप्रिया केशं पातु मुखं चण्डी भारती रुधिरप्रिया। कण्ठं पातु स्तनं पातु कपालं पातु चैव हि काली करालवदना विचित्रा चित्रघण्टिनी। वक्षस्थलं नाभिमूलं दुर्गा त्रिपुरसुन्दरी दक्षहस्तं पातु तारा सर्वाङ्गी शव्यमेव च। विश्वेश्वरी पृष्ठदेशं नेत्रं पातु महेश्वरी हृत्पद्मं कालिका पातु कण्ठं पातु नभोगतं। नारायणी गुह्यदेशं मेढ्रं मेढ्रेश्वरी तथा पादयुग्मं जया पातु सुन्दरी चाङ्गुलीषु च। षट्पद्मवासनी पातु सर्वपद्मं निरन्तरम्। इडा च पिङ्गला पातु सुषुम्ना पातु सर्वदा। धनं धनेश्वरी पातु अन्नपूर्णा सदावतु। राज्यं राज्येश्वरी पातु नित्यं मां चण्डिकावतु। जीवं मां पार्वती सम्पातु मातङ्गी पातु सर्वदा। छिन्ना धूमा च भीमा च भये पातु जले वने। कौमारी चैव वाराही नारसिंही यशो मम पातु नित्यं भद्रकाली श्मशानालयवासिनी। उदरे सर्वदा पातु सर्वाणि सर्वमङ्गला। जगन्माता जयं पातु नित्यं कैलासवासिनी। शिवप्रिया सुतं पातु सुतां पर्वतनन्दिनी। त्रैलोक्यं पातु बगला भुवनं भुवनेश्वरी। सर्वाङ्गं पातु विजया पातु नित्यं च पार्वती। चामुण्डा पातु मे रोमकूपं सर्वार्थसाधनी। ब्रह्माण्डं मे महाविद्या पातु नित्यं मनोहरा। लिङ्गं लिङ्गेश्वरी पातु महापीठे महेश्वरी। सदाशिवप्रिया पातु नित्यं पातु सुरेश्वरी। गौरी मे सन्धिदेशं च पातु वै त्रिपुरेश्वरी। सुरेश्वरी सदा पातु अश्मशाने च सवेवतु। कुम्भके रेचके चैव पूरके काममन्दिरे। कामाख्या कामनिलयं पातु दुर्गा महेश्वरी। डाकिनी काकिनी पातु नित्यं च शाकिनी तथा। हाकिनी लाकिनी पातु राकिनी पातु सर्वदा। ज्वालामुखी सदा पातु मुख्यमध्ये शिवावतु। तारिणी विभवे पातु भवानी च भवेवतु। त्रैलोक्यमोहनी पातु सर्वाङ्गं विजयावतु। राजकुले महाद्युते संग्रामे शत्रुसङ्कटे। प्रचण्डा साधकं मां च पातु भैरवमोहनी। श्रीराजमोहिनी पातु राजद्वारे विपत्तिषु। सम्प्रत्प्रदा भैरवी च पातु बालबलं मम। नित्यं मां शम्भुवनिता पातु मां त्रिपुरान्तका। इत्येवं कथितं रहस्यं सर्वकालिकं। भक्तिदं मुक्तिदं सौख्यं सर्वसम्पत्प्रदायकं। यः पठेत् प्रातरुत्थाय साधकेन्द्रो भवेद्भुवि। कुजवारे चतुर्दश्या ममायां मन्दवासरे। यः पठेत् मानवो भक्त्या स याति शिवमन्दिरं। गुरौ गुरुं समभ्यर्च्य यः पठेत् साधकोत्तमः। स याति भवनं देव्याः सत्यं सत्यं न संशयः। एवं यदि वरारोहे पठेद्भक्तिपरायणः। मन्त्रसिद्धिर्भवेत् तस्य चाचिरान्नात्र संशयः। सत्यं लक्ष्यपुरश्चर्यफलं प्राप्य शिवां यजेत्। राजमार्गं शिवमार्गं प्राप्य जीवः शिवो भवेत्। पठित्वा कवचं स्तोत्रं मुक्तिमाप्नोति निश्चितम्। पठित्वा कवचं स्तोत्रं दशविद्यां यजेद्यदि। विद्यासिद्धिर्मन्त्रसिद्धिर्भवत्येव न संशयः। तदैव ताम्बूलैः सिद्धिर्जायते नात्र संशयः। असवसिद्धिश्चिता सिद्धिर्दुर्लभा धरणीतले। अयत्नसुभगा सिद्धिस्ताम्बूलान्नात्र संशयः। निशामुखे निशायाञ्च महाकाले निशान्तके। पठेद्भक्त्या महेशानि गाणपत्यं लभेत् स यः। श्रीमुण्डमालातन्त्रान्तर्गत श्रीमहागौरी महादुर्गा महाविद्या कवचं सम्पूर्णं। जय जय श्री दुर्गार्पणमस्तु। ॐ देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः। महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम्। अष्टमं महागौरी त्रिनेत्रां। वराभीतिकरां त्रिशूल डमरूधरां महागौरी भजें। पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां। मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलमण्डितां। प्रफुल्लवन्दना पल्लवाधरां। कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया आद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। सर्वसिद्धिप्रद महागौरी कवचम्। सदाशिवर्षिर्देवी उष्णिक्छन्दः उदीरितं विनियोगश्च देवेशी सततं मन्त्रसिद्धये। मस्तकं पार्वती पातु पातु पञ्चाननप्रिया केशं पातु मुखं चण्डी भारती रुधिरप्रिया कण्ठं पातु स्तनं पातु कपालं पातु चैव हि काली करालवदना विचित्रा चित्रघण्टिनी वक्षस्थलं नाभिमूलं दुर्गा त्रिपुरसुन्दरी दक्षहस्तं पातु तारा सर्वाङ्गी शव्यमेव च विश्वेश्वरी पृष्ठदेशं नेत्रं पातु महेश्वरी हृत्पद्मं कालिका पातु कण्ठं पातु नभोगतं नारायणी गुह्यदेशं मेढ्रं मेढ्रेश्वरी तथा पादयुग्मं जया पातु सुन्दरी चाङ्गुलीषु च षट्पद्मवासनी पातु सर्वपद्मं निरन्तरम् इडा च पिङ्गला पातु सुषुम्ना पातु सर्वदा धनं धनेश्वरी पातु अन्नपूर्णा सदावतु राज्यं राज्येश्वरी पातु नित्यं मां चण्डिकावतु जीवं मां पार्वती सम्पातु मातङ्गी पातु सर्वदा छिन्ना धूमा च भीमा च भये पातु जले वने कौमारी चैव वाराही नारसिंही यशो मम पातु नित्यं भद्रकाली श्मशानालयवासिनी उदरे सर्वदा पातु सर्वाणि सर्वमङ्गला जगन्माता जयं पातु नित्यं कैलासवासिनी शिवप्रिया सुतं पातु सुतां पर्वतनन्दिनी त्रैलोक्यं पातु बगला भुवनं भुवनेश्वरी सर्वाङ्गं पातु विजया पातु नित्यं च पार्वती चामुण्डा पातु मे रोमकूपं सर्वार्थसाधनी ब्रह्माण्डं मे महाविद्या पातु नित्यं मनोहरा लिङ्गं लिङ्गेश्वरी पातु महापीठे महेश्वरी सदाशिवप्रिया पातु नित्यं पातु सुरेश्वरी गौरी मे सन्धिदेशं च पातु वै त्रिपुरेश्वरी सुरेश्वरी सदा पातु श्मशाने च सवेवतु कुम्भके रेचके चैव पूरके काममन्दिरे कामाख्या कामनिलयं पातु दुर्गा महेश्वरी डाकिनी काकिनी पातु नित्यं च शाकिनी तथा हाकिनी लाकिनी पातु राकिनी पातु सर्वदा ज्वालामुखी सदा पातु मुख्यमध्ये शिवावतु तारिणी विभवे पातु भवानी च भवेवतु त्रैलोक्यमोहनी पातु सर्वाङ्गं विजयावतु राजकुले महाद्युते संग्रामे शत्रुसङ्कटे प्रचण्डा साधकं मां च पातु भैरवमोहनी श्रीराजमोहिनी पातु राजद्वारे विपत्तिषु सम्प्रत्प्रदा भैरवी च पातु बालबलं मम नित्यं मां शम्भुवनिता पातु मां त्रिपुरान्तका। इत्येवं कथितं रहस्यं सर्वकालिकम्। भक्तिदं मुक्तिदं सौख्यं सर्वसम्पत्प्रदायकम्। यः पठेत् प्रातरुत्थाय साधकेन्द्रो भवेद्भुवि। कुजवारे चतुर्दश्या ममायां मन्दवासरे। यः पठेत् मानवो भक्त्या स याति शिवमन्दिरम्। गुरौ गुरुं समभ्यर्च्य यः पठेत् साधकोत्तमः स याति भवनं देव्याः सत्यं सत्यं न संशयः। एवं यदि वरारोहे पठेद्भक्तिपरायणः मन्त्रसिद्धिर्भवेत् तस्य चाचिरान्नात्र संशयः। सत्यं लक्ष्यपुरश्चर्या फलं प्राप्य शिवां यजेत्। राजमार्गं शिवमार्गं प्राप्य जीवः शिवो भवेत्। पठित्वा कवचं स्तोत्रं मुक्तिमाप्नोति निश्चितम्। पठित्वा कवचं स्तोत्रं दशविद्यां यजेद्यदि विद्यासिद्धिर्मन्त्रसिद्धिर्भवत्येव न संशयः। तदैव ताम्बूलैः सिद्धिर्जायते नात्र संशयः। असवसिद्धिश्चिता सिद्धिर्दुर्लभा धरणीतले। अयत्नसुभगा सिद्धिस्ताम्बूलान्नात्र संशयः। निशामुखे निशायाञ्च महाकाले निशान्तके पठेद्भक्त्या महेशानि गाणपत्यं लभेत् स यः। श्रीमुण्डमालातन्त्रान्तर्गत श्रीमहागौरी महादुर्गा महाविद्या कवचं सम्पूर्णं। जय जय श्री दुर्गार्पणमस्तु।